नमो उवज्जायाणम्, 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 नमो
अध्यायाणम् नमो अध्यायाणम् नमो अध्यायाणम् नमो अध्यायाणम् नमो अध्यायाणम् नमो अध्यायाणम् नमो अध्यायाणम् नमो अध्यायाणम् नमो अध्यायाणम् नमो अध्यायाणम् नमो अध्यायाणम् नमो अध्यायाणम् नमो अध्यायाणम् नमो अध्यायाणम् नमो अध्यायाणम् नमो अध्यायाणम् नमो अध्यायाणम् नमो अध्यायाणम् नमो अध्यायाणम् नमो अध्यायाणम् नमो अध्यायाणम् नमो अध्यायाणम् नमो अध्यायाणम् नमो अध्यायाणम् नमो अध्यायाणम् नमो अध्यायाणम् नमो अध्यायाणम् नमो अध्यायाणम् नमो अध्यायाणम् नमो अध्यायाणम् नमो अध्यायाणम् नमो अध्यायाणम् नमो अध्यायाणम् नमो अध्यायाणम् नमो अध्यायाणम्
नमो वज्जायाणम्, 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 नमो
अध्यायाणम् नमो अध्यायाणम् नमो अध्यायाणम् नमो अध्यायाणम् नमो अध्यायाणम्।